ओंकार बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मुख्यदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदम् मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वं अस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणि सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं। बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराणं पंचमस्कन्ध त्रयोविंशोऽध्यायः। शिशुमार चक्रर वर्णना। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरुर्गलितं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः। श्रीशुक उवाच अथ तस्मात् परतस्त्रयोदशलक्षयोजनान्तरतो यत्तद्विष्णुः परमं पदम् अभिवदन्ति यत्र महाभागवतो ध्रुव औत्तानपादिरग्निनेन्द्रेण प्रजापतिना कश्यपेन धर्मेण च समकालयुग्भिः सबहुमानं दक्षिणतः क्रियमाण इदानीम् अपि कल्पजीविनाम् आजीव्य उपास्ते तस्येहानुभाव उपवर्णितः। स हि सर्वेषां ज्योतिर्गणानां ग्रह नक्षत्रादीनाम् अनिमिषेणां व्यक्तरंहसा भगवता कालेन भ्राम्यमाणानां स्थाणुरिवास्तम्भ ईश्वरेण विहितः शश्वत् अवभासते। यथा मेढिस्तंभ आक्रमणपशवः संयोजिता स्त्रीभिः सर्वनैर्यथा स्थानं मण्डलानि चलन्त्येवं भगणाग्रहादय एतस्मिन् अन्तर्बहिर्योगेन कालचक्र आयोजिता ध्रुवम् एवावलम्ब्य वायुरोर्दीर्यमाणा आकल्पान्तं परिचक्रमन्ति नभसि यथा मेधा श्येनोदयो वायुवशः कर्मसारसः परिवर्तन्ते एवं ज्योतिर्गणा
प्रकृतिपुरुषसंयोगानुगृहीता कर्मनिर्मितगतयो भुवि न पतन्ति। केचन्नत्यज्योतिर्निकं शिशुमारसंस्थानेन भगवतो वासुदेवस्य योगधारणायामनुवर्णयन्ति। यस्य पुच्छाग्रे वाक्शिरसः कुण्डलीभूतदेहस्य ध्रुव उपकल्पितस्तस्य लाङ्गुले प्रजापतिरग्निरिन्द्रो धर्म इति पुच्छमूले धाता विधाता च कट्यां सप्तर्षयः। तस्य दक्षिणावर्तकुण्डलीभूतशरीरस्य जान्युद्गयनानि दक्षिणपार्श्वे तु नक्षत्राण्युपकल्पयन्ति, दक्षिणायनानि तु सव्ये। यथा शिशुमारस्य कुण्डलाभोगसन्निवेशस्य पार्श्वयोरुभयोरपव्यवाः समसंख्या भवन्ति। पृष्ठे तुजवीथि आकाशगङ्गा चोदरतः। पुनर्वसु पुष्यौ दक्षिणवामयोः शृण्योरार्द्राश्लेषे च दक्षिणवामयोः पश्चिमयोः पादयोरभिजित उत्तराषाढे दक्षिणवामयोर्नासिकैर्यथा संख्यं श्रवणपूर्वाषाढे दक्षिणवामयोर्लोचनयोर्धनिष्ठां मूलां च दक्षिणवामयोः कर्णयोर्मघादि अन्यस्त नक्षत्राणि दक्षिणायनानि वामपार्श्ववङ्क्रीषु जुञ्जित। तथैव मृगशीर्षादि अनुदगगयनानि दक्षिणपार्श्ववङ्क्रीषु प्रातिं लोम्येन प्रजुञ्जीत। शतभिषा ज्येष्ठे स्कन्धयोर्दक्षिणवामयोर्न्यसेत्। उत्तराह्ना बगस्तिरधरोहानौ जमो मुखेषु च अङ्गारकः शनैश्चर उपस्थे। बृहस्पतिः ककुदी वक्षसादित्यो हृदये नारायणो मनसि चन्द्रो नाभ्यामुषणा स्तनयोरश्विनौ बुधः प्राणपानयोः राहुर्गणे केतवः सर्वाङ्गेषु रोमसु सर्वे तारागणाः। एतदुभयव भगवतो विष्णुः सर्वदेवतामयं रूपमहरहः सन्ध्यायां प्रयतो वाग्दतो निरीक्ष्यमाणो उपतिष्ठेत। नमो ज्योतिर्लोकाय कालायनाय निमिषां पतये महापुरुषाय अभिधीमहीति। ग्रहर्क्षतारायाम् आधिदैविकम् पापामहं मन्त्रकृतां त्रिकालं। ग्रहर्क्षतारामयमाधिदैविकं पापामहं मन्त्रकृतां त्रिकालं। नमस्यतः स्मरतो वा त्रिकालं नश्येत तत्कालमाशु पापम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे शिशुमारसंस्थावर्णनं नाम त्रयोविंशोऽध्यायः। भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं। यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते। श्रीकृष्णार्पणमस्तु। श्रीकृष्णार्पणमस्तु। श्रीकृष्णार्पणमस्तु।